शिवाय वक्रतुण्डमहाकाय सूर्यकोटीसमप्रभा निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा सर्वमङ्गलमाङ्गल्य शिवे सर्वार्थसाधिके शरणेत्रम्बके गौरी नारायणी नमोऽस्तु ते मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजं मङ्गलं पुण्डलीकाक्षाय मङ्गलाय तनोहरी कराग्रे वसते लक्ष्मी कर्मधे सरस्वती करमूले तु प्रभाते करदर्शनम् समुद्रवसने देवी पर्वस्तने मण्डिते विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमास्वमे त्वमेव माता पिता त्वमेव त्वमेव सखा त्वमेव त्वमेव त्वमे विद्या द्रवं त्वमे त्वमेव सर्वं मम देव गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरुवेर् नमः सदा सर्वदा योग तुझा घडावा तुझे कारणी देह देहमाजा पडावा उपेक्षु नको गुण

दया आठवीता राशि नमस्कार माश्री ज्ञानेश्वराशि जय जय जयुवीर सम सूर्याय नमः मित्रा नम ओवे नम ओा नमः, ओम पुष्पे नमः, नम िण्यगर्भाय नमः द्याय नमः ॐ सावित्री नमः ॐ अर्काय नमः ॐ भास्करय नमः ॐ सूर्याय नमः ॐ रवये नमः ॐ मित्राय नमः ॐ ॐ फलाय नमः ॐ पुष्पे नमः ॐ हिरण्यगर्भाय नमः ॐ नमः ॐ आदित्याय नमः ॐ सावित्रे नमः ॐ मर्काय नमः ॐ

ओम हिरण्यगर्भाय नमः ओम मारिचे नमः ओम आदित्याय नमः ओम सावित्रे नमः ओम अर्काय नमः ओम भास्करा नमः ॐ खगाय नमः ॐ पुष्पे नमः ॐ हिरण्यगर्भाय नमः ओम आदित्याय नमः ओम सावित्रे नमः ओम वरकाय नमः ओम भास्कराय नमः ओम सूर्याय नमः ओ ॐ आदित्याय नमः ॐ सावित्रे नमः ॐ मर्काय नमः ॐ भास्कराय नमः ॐ सूर्याय नमः ཡོད uh -huh. पुष्पे नमः ॐ हिरण्यगर्भाय नमः ॐ मारिचे नमः ॐ आदित्याय नमः ॐ सार्काय नमः ॐ भास्करा प्रचोदयात् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यो प्रचोदयात् ॐ आदित्याय विद्महे दिवाकराय धीमहि जूदय